जय गुरुजी। अथ श्री शिवमहापुराणे तृतीयायां शतरुद्रसंहिता अथैकोनविंशोऽध्यायः। नन्दीश्वर उवाच। अथान्यचरितं शम्भो शृणु प्रीत्या महामुने यथा बभूव दुर्वासा शङ्करो धर्महेतवे ब्रह्मपुत्रो बभूवाति तपस्वी ब्रह्मवित् प्रभु अनसूयापतिर्धीमान् ब्रह्माज्ञा प्रतिपालक सुनिर्देशाद ब्रह्मणो हि सत्रिकः पुत्रकाम्यया सत्र्यक्षकुलनामानं ययो च तपसे गिरिं प्राणानायम्य विधिवनिर्विन्द्या तटिनीतटे तपश्वचार सुमहदन् द्रोब्दशतं मुनि य एक ईश्वरः कश्चिद् विकारी महाप्रभु स मे पुत्रवरं दद्यादिति निश्चितमानस बहुकालो व्यतीयाय तस्मिस्तपति सत्तपः आविर्बभूव तस्मात्तु शुचिर्ज्वाला महीयसी तया सन्निखिला लोका दग्धप्राया मुनीश्वरा तथा सुरर्षयः सर्वे पीडिता वासवादय अथ सर्वे वासवाद्या सुराश्च मुनयो मुने ब्रह्मस्थानं ययुषीघ्रं तज्ज्वालातिप्रपीडिता नत्वा नुत्वा विदिन्देवास् तत्सवधूख्यान्यवेदयन् ब्रह्मा सह सुरैस्तात विष्णुलोकं यथा ययावरं तत्र गत्वा रमानाथं नत्वा नुत्वा विधिसुरे स्वदुःखं तत्समाचख्यो विष्णवेनन्तकं मुने विष्णुश्च विधिना देवे रुद्रस्थानं ययो द्रुतं हरं प्रणम्य तत्रेत्य तुष्टाव परमेश्वरं स्तुत्वा बहुतया विष्णुं स्वदुःखं च न्यवेदयत् सर्वं ज्वालासमुद्धृतम् एतृश्च तपसः परम्। अथ तत्र समेतास्तु ब्रह्मविष्णुमहेश्वरा मुने सम्मन्त्रयाचक्रुरन् योन्यं जगतां हितं तदा ब्रह्मादयो देवास्त्रयस्ते वरदर्शभा जग्मुस्तदाश्रमं शीघ्रं वरं दातुं तदर्शये स्वचिह चिह्न तांस्तांस दृष्ट्वा त्रिमूर्निसत्तम प्रणनाम चतुष्टाव वाग्भिरिष्टाभिरादरात् ततः स विस्मितो विप्रस्तान् उवाच कृताञ्जलि ब्रह्मपुत्रो विनीतात्मा ब्रह्मविष्णुहराभिधान्। अत्रिरुवाच हे ब्रह्मन् हे हरे रुद्र पूज्यस्त्री जगतां मता प्रभवश्वेश्वरा सृष्टिर्रक्षासंहारकारका एक एव मयाद्यात ईश्वरः पुत्रहेतवे यः कश्चिदीश्वरः ख्यातो जगतां स्वस्त्रिया सह यूयं त्रयसुरा कस्मात् दागता वरदर्शभा एतन्मे संशयं छित्त्वा ततो दत्तेप्सितं वरम् इति श्रुत्वा वचस्तस्य प्रत्युचुस्ते सुरास्त्रय यादृक्कृतस्तते सङ्कल्प तथैवा भुन्मुनीश्वर वयं त्रयो भवेशाना समाना वरदर्शभा अस्मदंश भवास्तस्त स्माद्भविष्यन्ति सुतास्त्रय विदिता भुवने सर्वे पितरौ कीर्तिविवर्धना इत्युक्त्वा ते त्रयो देवा स्वधामानि ययुर्मुदा वरं लब्ध्वा मुनिसोऽथ जगाम स्वाश्रमं। मुदा। युतो न सूयया प्रीतो ब्रह्मानन्दप्रदो मुने। अथ ब्रह्मा हरिशम्भुर्वतेरुस्त्रियां तत पुत्ररूपे प्रसन्नास्ते नानालीलाप्रकाशका। विदेरंशाद्विदुर्जज्ञे अनसूयायां मुनीश्वरात् आविर्बभूवो दधितः क्षिप्तो देवैः स एव हि। विष्णोरंशास्त्रियां तस्याम् अत्रिर्दत्तो व्यजायत संन्यासपद्धतिर्येन वर्धिता परमा मुने। दुर्वासा मुनिशार्दूलः शिवांशां मुननिसतम् जज्ञे तस्या स्त्रिया मन्त्रेर्वरधर्म प्रवर्तकः। भूत्वा रुद्रश्च दुर्वासा ब्रह्मे तेजो विवर्धन चक्रे धर्म परीक्ष्याच्च बहूनां स दयापर। सूर्यवंशे समुत्पन्नो योऽम्बरीषो नृपो भवत् तत्परीक्षामकार्षीत् स तां शृणु त्वं मुनीश्वर। सोऽम्बरीषो नृपवरः सप्तद्वीपरसापति नियमं हि चकारासा एकादश्या व्रते दृढम्। एकादश्या व्रतं कृत्वा द्वादश्यां चैव पारणामि करिष्यामीति सुदृष्टस्य सङ्कल्पस्तु नराधिप। ज्ञात्वा तन्नियमं तस्य दुर्वासा मुनिसत्तम। तदन्तिकं गतः शिष्ये बहुभिः शङ्करांशज। पारणे द्वादशीं स्वल्पां ज्ञात्वा यावत् स भोजनं कर्तुं व्यवसितस्तावदा गतं सन्यमन्त्रयं यत्। ततः स्नानार्थमगमत् दुर्वासा शिष्यसंयुत। विलम्बं कृतवास्तत्र परीक्षार्थं मुनिर्बहु। धर्मविघ्नं तदा ज्ञात्वा स नृपशास्त्रशासनात् जलं प्राश्य स्थितस्तत्र तदागमनकाक्षया। एतस्मिन्नन्तरे तत्र दुर्वासा मुनिरागत कृताशनं नृपं ज्ञात्वा परीक्षार्थं धृताकृति। चुक्रोधाति नृपे तस्मिन् परीक्षार्य वृषस्य स प्रोवाच वचनं तुग्रं स मुनिं शङ्करांशज। दुर्वासा उवाच मां निमन्त्र्य नृपाभोज्य जलं पीतं त्वया दम दर्शयामि फलं तस्य दुष्टुदण्डधरोह्ययम्। इत्युक्त्वा क्रोधतां राक्षो रूपं दग्धुं समुद्यत। समुत्तस्थो द्रुतं चक्रं तत्स्थं रक्षार्यमेश्वरं प्रज्वालातीतं चक्रं मुनिं दग्धुं सुदर्शनं। शिवरूपं तमज्ञात्वा शिवमायाविमोहितम्। एतस्मिन्नन्तरे व्योम वाण्युवाचा शरीरिणी अम्बरीषं महात्मानं ब्रह्मभक्तं च वैष्णवं। व्योमवाण्युवाच सुदर्शनमिदं चक्रं हरये शम्भुनार्पितं शान्तं कुरु प्रज्वलितमद्यं दुर्वाससे नृप। दुर्वासायं शिवं साक्षात् चक्रं हरयेर्पितम्। एवं साधारणमुनिं न जानीहि नृपोत्तम। तव धर्मपरीक्षार्थम् आगतोऽयं मुनीश्वर। शरणं याहि तस्याशु भविष्यत्यन्यथा लय। नन्दीश्वर उवाच इत्युक्त्वा च नभोवाणी वीरराम मुनीश्वर। अस्तावित्सहरांशां तमम्बरीशोऽपि चादरात्। अम्बरीषुवाच यद्यस्ति दत्तमिष्टं च स्वधर्मो वा स्वनुष्ठित कुलं नो विप्रदैवं वं चेद्वरेरस्त्रं प्रशाम्यतु। यदि नो भगवान् प्रीतो मद्रक्तो भक्तवत्सल सुदर्शनमिदं चास्त्रं प्रशाम्यतु विशेषत। नन्दीश्वर उवाच इति स्तभवति रुद्राग्रे शिवं चक्रं सुदर्शनम् अशाम्यत् सर्वथा ज्ञात्वा तं शिवांशं सुलब्धधि। अथाम्बरीष स नृपः प्रणनाम च तं मुनिं शिवावतारं संज्ञाय स्वपरीक्षार्थमागतं। सुप्रसन्नो बभूवाथ स मुनिशङ्करांशज भुक्त्वा तस्मै वरं दत्त्वा स्वाभीष्टं स्वालयं ययो। अम्बरीष परीक्षाया दुवसेश्वरितं मुने प्रोक्तमन्यचरित्रं त्वं शृणु तस्य मुनीश्वर। पुनर्दाशरथेश्चक्रे परीक्षां नियमेन वै मुनिरूपेण कालेन यकृतो नियमो मुने। तदैव मुनिना तेन सौमित्री प्रेषितो हठात् तं तत्याजद्रुतं रामबन्धुप्रणवशान्मुने। सा कथा विदिता लोके मुनिभिर्बहुधोतिता नातो मे स्वतरा प्रोक्ता ज्ञात्या तस्यर्वथा बुधे। नियमं सुदृढं दृष्ट्वा सुप्रसन्नो भवन्मुनि दुर्वासा सुप्रसन्नात्मा वरं तस्मै प्रदत्तवान्। श्रीकृष्णनियमस्यापि परीक्षां स चकारः तां शृणु त्वं मुनिश्रेष्ठ कथयामि कथां च ताम्। ब्रह्मप्रार्थनाया विष्णुर्वसुदेवसुतोऽभवत् धराभारावतारार्थं साधूनां रक्षणाय च। हत्वा दुष्टान् महापापन् ब्रह्मद्रोहकारन् खलान् ररक्ष निखिलान् साधून् ब्राह्मणान् कृष्णनामभाक्। ब्रह्मभक्तिं चकराति स कृष्णो वसुदेवज नित्यं हि भोजयामास सुरसां ब्राह्मणां बहून्। ब्रह्मभक्तो विशेषेण कृष्णश्वेति प्रथामगात् संद्रष्टुकामसमुनि कृष्णान्तिकमगान्मुने। रुक्मिणीसहितं कृष्णं मग्नं कृत्वा रथे स्वयं संयोज्य संस्थितो वाहं सुप्रसन्न अवाहतं। मुनिरथा समुत्तीर्य तां दृढता परां तस्मै भूत्वा सुप्रसन्नो वज्रागत्ववरं ददौ। धुनदामेकदा स्नानं कुर्वन्नग्रो बभूवः लज्जितो भून् मुनिश्रेष्ठो दुर्वासा कौतुकी मुने। तज्ञात्वा द्रौपदी स्नानं कुर्वती तत्र चादरात् तल्लज्जां छादयामास भिन्नस्वाञ्चलदानत। तदादाय प्रवाहेन गतं स्वनिकटं मुनि तेनाच्छाद्य स्वगुह्यं च तस्यै तुष्टो बभूवस। द्रौपद्यै च वरं प्रादात् दच्चलविवद्वर्धनं। पाण्डवान् सुखिनश्चक्रे द्रौपदी त्वद्वरात् पुनः। हंसडिम्पो नृपो कौचित् स्वावमानकरो खलो दत्त्वा निदेशं च हरेणार्शयामास स प्रभु। ब्रह्मतेजो विशेषेण स्थापयामास भूतले सन्न्यासपद्धतिश्चैव यथाशास्त्रविधिक्रम। बहूनुद्वारयामास सोपदेशं विबोध्यय च। ज्ञानं दत्त्वा विशेषेण बहून्मुक्ताश्वकारस इत्यं चक्रे स दुर्वासा विचित्रं चरितं बहु। धन्यं यशस्यमायुष्यं शृण्वत सर्वकामद। य इदं शृणुयाद्वक्त्या दुर्वासश्वरितमुदा श्रावयेद्वा परान्यश्च स सुखी ह परत्र च। इति श्रीशिवमहापुराणे तृतीयायां रुद्रसंहितायां दुर्वासवचरित्रवर्णनं नामैकोनविंशोऽध्यायः। जय गुरुजी।